वाग्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणेषितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषिषितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चंद्रमा मे मनसि श्रुतः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः श्रोत्रगो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पापो मे रेतसि श्रुताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रुताः शरीरगो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रुताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रुतः बलगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रुतः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रुतः मन्योर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा महात्मनि श्रुतः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्ममात्मा पुनरायुरागात पुनः प्राण पुनराकूतमागात वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्ववृतस्य गोपाः महामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसांब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्टोमात्मने नेत्रत्रयाय वोषट् सर्वकृत्वात्मने अस्त्राय भट् ऊर्भुवः सुवरोमिति दिग्बन्धः
पापाताळनभस्तलांत भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्पाटिकलिङ्गमौळिविलसत् पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्याये दीप्सित सिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्ड व्याप्त देहा भसित हिमरुचा भासमाना भुजङ्गै कण्ठे काला कपर्दा कलित शशिकला चण्डको दण्ड हस्ता रक्षा रुद्राक्षमाला प्रकटित विभवा शाम्भवा मूर्ति भेदाः रुद्र श्री रुद्र सूक्त प्रकटित विभवा न प्रयच्छन्तु सौख्यम् तत्पुरुषाय विद्महे सहस्राक्ष महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। सर्वेश्वराय विद्महे शूलहस्ताय धीमहि तन्नो रुद्र प्रचोदयात्। पुरुषस्य विद्महे सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्। शं च मे मयश्च मे प्रियं च मेनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सूच्च मे प्रसूच्च मे सीरं च मे लयश्च मन् ऋतं च मे अमृतं च मे अयक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे दा
दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् स भूमिं विश्वतो वृत्वा अत्यतिष्ठत् दशाङ्गुलम् पुरुष एवेदकुं सर्वम् यद्भूतम् यच्छभव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अलोचायागुश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादूर्वौ दैत्पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वम् व्यक्रामत् साशनानशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म हिम शरद्दभिः सप्तास्यासन् परिदयः त्रिसप्तः समिद कृताः देवा यद्यज्ञम् तन्वानाः अवर्धन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवायजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वमुदः सम्प्रतम् पृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वमुदः मृजः सामानि जग्भिरे छन्दागुंसि जग्भिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः गावो हजग्भिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यददुः कथिताव्यकल्पयन् मुखम् किमस्य कौ बाहु का ऊरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् शीष्णोद्यौ समवर्तत पद्म्याम् भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वा विवदन्यतास्ते दादा पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्च तस्रः तमेवम् विद्वान् अमृत इह भवति नान्यम् पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनाकम् महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिव्यैरसाः च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदद भूममेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् महीषीणाम् पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवाः प्रेतदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवाः सन्वशे त्रिशते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाणम् अमुम् मनिषाण सर्वम् मनिषाण
नमस्ते रुद्रमन्यव उतोतयिषवे नमः। नमस्ते अस्तु दन्वने बाहुभ्याम् उतते नमः। यातयिषु शिवतमा शिवम् बभूव ते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडय याते रुद्र शिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्तापि चाकशीः। यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे। शिवाम् गिरित्रताम् कुरु माहि गुंसि पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशा च वदामसि। यथा न सर्वविज्जगदयक्ष्मगुंसुमना असत्। अद्य वोच दधि वक्ता प्रथमो दैव्योऽभिषक्। अहीगुश्च सर्वा आजम्बयन् सर्वा आश्च यातु धान्यः। असौ यस्ताम्रो अरुण उद बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रिता। सहस्रशो अवैशागुं हेण ईमहे। असो यो अवसर्पति नीलग्रीवो विलोहितः। उतैनम् गोपा अदृशन्न दृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वा नोऽहं तेभ्यो अकरन्नमः। प्रमुञ्च दन्वदस्त्वमुभयोरात्रियोर्ज्याम्। याश्च ते हस्त इषव पराता भगवो वप। अवतत्य दनुस्त्वगुं सहस्राक्षशतेषु ते। निशीर्य शल्याणामुखा शिवो न सुमना भव। त्रिज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उत। अनिशन्नस्येषव आभुरस्य निशङ्गतिः। याते हेतिर्मीडुष्टमहस्ते बभूव ते तनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नाथताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यादवदन्दने। परिते दन्वनो हेतिरस्मान् तृणक्तु विश्वतः। अधो य इषुते स्तवारे अस्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः
पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पथिनां पतये नमो नमो भवृशाय दिव्यादिनेनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वदानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोषाया क्रन्दयते पद्धीनां पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमः कुकुभाय निषङ्गिणे एस्तेनां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सखाभिभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो वसिमद्भ्यो नक्तं चरद्भ्यप्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो दन्वादिभ्यश्चभो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्चभो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमो अस्यभ्यो विद्यद्भ्यश्च भो नमो नमः आसीनेभ्य शयनेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्य सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमः आव्याधिनीभ्यो विविद्यन्तिभ्यश्च भो नमो नमः उगणाभ्यस्त्रगुंहतिभ्यश्च भो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्य क्षुल्लकेभ्यश्च भो नमो नमो रथिभ्यो अरथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानीभ्यश्च भो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च भो नमो नमः शुक्रेभ्यो धन्वकृभ्यश्च भो नमो नमो मृगयोभ्यः श्वनिभ्यश्च भो नमो नमः श्वभ्यश्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कबर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतदन्दने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृत्ताय च संवृद्वने च नमो अग्र्याय च प्रथमा
कामाय च नम आशवे च चिराय च नम शीघ्रियाय च शिव्याय च नम ऊर्म्याय च वस्वन्याय च नम श्रोतस्याय च रीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नम पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नम सोऽप्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नम श्लोक्याय च वसाम्याय च नमो वन्याय च कक्ष्याय च नम श्रवाय च प्रतिश्रवाय च नम आशुषेणाय च शुरथाय च नम शूराय च बभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नम श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेशवे च युधिने च नम स्वायुधाय च सुदन्वने च नम श्रुत्याय च पत्याय च नम काट्याय च नीप्याय च नम ध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नम कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नम ईत्र्याय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नम सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नम शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नम शम्भवे च मयोभवे च नम शङ्कराय च मयस्कराय च नम शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नम पार्याय च भार्याय च नम प्रतरणाय चोत्तरणाय च नम आधार्याय च लाध्याय च नम षष्ट्याय च पेण्याय च नम सिकत्याय च प्रवाह्याय च नम हिरण्याय च प्रपत्याय च नम किगुंशिलाय च क्षयनाय च नम कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नम काट्याय च गह्वरेष्ठाय च नमो ओहृदयाय च निवेष्ट्याय च नम पागुंसव्याय च रजस्याय च नम शुष्क्याय च हरेत्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्याय च नम पर्ण्याय च पर्णसध्याय च नमो अपगुरमाणाय च भिघ्नते च नम आकिदते च प्रकिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रं नीललोहित येषां पुरुषाणां येषां पशूनां मा भेमारोमो येषां किञ्चन मम ज्ञाते रुद्र शिवा तनु शिवा विश्वाह वेशजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तव से कपर्दिने एष यद्वीराय व्रवरामहे मतिम्
दशम सद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्नदापुरम् मृडानो रुद्रो तनो मयस्कृति क्षयस्तीराय नमसामि धेमते यच्चम् च योश्च मनुराय जे पिता तदश्यावतव रुद्र प्रणीतो मानो महान्तमुदमानो अर्भकम् मान कुक्षम् तमुदमान कुक्षितम् मानो गतिः पितरम् मोदमातरम् प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषी मानो गोषु मानो अश्वेषु रीरिषः वीरा मानो रुद्रभावितो वदेर्हविष्मन्तो नमसामि धेमते आराते गोग्न उत पूरुषग्ने क्षयद्वीराय सुं नमस्ते ते अस्तु रक्षा च नो अधिच्च देव ब्रूह्यता च न शर्म यच्च द्विवर्हाः स्तुहि श्रुतम् गर्त सदम् युवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडा जरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः हरिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मतिरगायोः हवस्थिरा भगवद्यस्तनुष्वमीष्वस्तोकाय तनयाय मृडय नीडुष्टव शिव तम शिवो न सुमना भव परमे वृक्ष आयुर्दन्निताय कृष्टिम् वसान आचर विनाकम् विव्रदागहि विकिरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मिन्निव पन्तु ताः सहस्राणि सहस्रता बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयो जने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाः क्षितिकण्ठाः शर्वा अध क्षमाचराः नीलग्रीवाः क्षितिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकास कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पतिरक्षय ऐलवृदाय व्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः यदेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयो जने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् ये अन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिचीर्दशोदीचीर्दशोर्ध्वस्तेभ्यो नमस्ते नो मृडयन्तु तेयम् द्विष्मो यश्च नो वेष्टितम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सुय ओषधीषु यो रुद्रो विश्व भुवनाभिवेश तस्मै रुद्राय नमो अस्तु तमुष्टुहीयस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वाहामहे सौ मनसाय रुद्रम् नमो भोभिर्देवमसुरम् दुवस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे ते विश्ववेश्वरो यगुम् शिवाभिमर्षणः
एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वादभयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व सदाशिवो मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे अपानश्च मे व्याधश्च मे असुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे हस्तानि च मे परोपुंषि च मे शरीराणि च मे जैष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे कृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपतं च मृतं च मरतिश्च मे कृप्तं च मे कृप्तिश्च मे मदिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सुश्च मे प्रसूश्च मे सीरं च मे लयश्च मरुतं च मे वृतं च मे अयक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सोषा च मे सुदिदं च मे मधुच मे सक्तिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे चैत्रं च औतिथ्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कूयवाच मे अन्नं च मे अक्षुश्च मे व्रीहयश्च मे यवाश्च मे आशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्पाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अलवश्च मे शामकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे निगताश्च मे
पदस्पतयश्च मे हिरण्यं च मे अयश्च मे सीसं च मे रुपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मा आपश्च मे विरुदश्च मा औषधयश्च मे कृष्टपच्यं च मे अकृष्टपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे पशु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मा एमश्च मा इतिश्च मे गतिश्च मे अग्निश्च मा इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे गौ च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे अधिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे महेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे औष्णश्च मे पाग्निवतश्च मे हरियोजनश्च मे चिद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाच्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आघवनीयश्च म आग्नेहीद्रं च मे हविर्दानं च मे गृहश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अभृतश्च मे स्वागाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे शक्परिरङ्गुलयोगिशश्च मे यज्ञेन कल्पन्ता ऋक् च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोः वृष्ट्या बृहद्रतन्त्रे च मे यज्ञेन कल्पिता च मे दिद्यौ हि च मे पञ्चवाच्य मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्य मे तुर्यौ हि च मे अष्टवाच्य मे पष्टौ हि च म उक्षा च मे वशा च म वृषभश्च मे देहश्च मे अनड्वाच्य मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां व्याधो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च
मे चतुश्रश्च च मे अष्टौश्च मे द्वादश च मे षोडश च मे द्विगुंशतिश्च मे चतुर्विगुंशतिश्च मे अष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च शुभश्च मूर्धा च यश्नियश्चाध्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च देवहोर्मनुर्यज्ञ निर्बृहस्पतिरुक्ता मदानी शगुंसि षद्विश्वे देवाः सुमुक्तवाच पृथिवी माधर्मा माहिगुंसि मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमती देवेभ्यो वाच मुध्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु शान्ति शान्ति।